भविष्यपुराणम् उत्तरपर्व चतुश्चत्वारिंशदधिकशततमोऽध्यायः। गणनाथ शान्तिविधिवर्णनम्। युधिष्ठिरोवाच शान्तिं कथय देवेश गणनाथस्य मे विभो यं कृत्वा सर्वदुर्गाणि तरते मानवोऽखिलः। श्रीकृष्णोवाच शान्तिं वक्ष्यामि राजेन्द्र गणनाथ प्रियां परां यस्य आचरणेनैव सर्वारिष्टक्षयो भवेत्। विनायकं कर्माविघ्नसिद्ध्यर्थं विनिबोधत स्वप्ने वगाहतेत्यर्थं जलं मुण्डांश्च पश्यति। काषाय वाससश्चैव क्रव्यदानधिरोहति अपमूर्धैषवे रुद्रैः सहैकत्र च तिष्ठति। व्रजन्नपि तथात्मानं मन्यते नो गतं परैः विफलारम्भः संसीदत्यनिमित्ततः। तेनोपसृष्टो लभते न राज्यं राजनन्दनः कुमारी न च भर्तारम् अपत्यं गर्भेणि तथा। आचार्यत्वं श्रोत्रियश्च न शिष्योऽध्यापनं तथा वणिग्लाभं न चाप्नोति न कृषिं च कृषीवलः। स्नपनं तस्य कर्तव्यं पुण्येह्निविधिपूर्वकं गौरसर्षपकल्केन राज्येनोत्सादितस्य तु। सुगन्धकुङ्कुमालिप्त शरीरशिरसस्तथा भद्रासनोपविष्टस्य स्वस्ति वाच्य द्विजांशुभान्। अश्वत्थानात् गजस्थानात् वल्मीकात् सङ्गमाध्रदात् मृत्तिकां रोचनां गन्धान् गुग्गुलं चाप्सु निक्षिपेत्। यदा हृता ह्येकवर्णैर्मनोभिकलशैर्हृदात् चर्मण्यानर्डुहे रक्ते स्थाप्य भद्रासनं तथा। सहस्राक्षं शतधारं ऋषिणा वचनं कृतं तेन त्वामभिषिञ्चामि पावमान्ये पुनन्तु ते। भगं ते वरुणो राजा भगं सूर्यो बृहस्पतिः भगमिन्द्रश्च वायुश्च भगं सप्तर्षयो ददुः। यत्ते केशेषु दौर्भाग्यं सीमन्ते यच्च मूर्धनि ललाटे कर्णयोरक्ष्णोरापस्तद्घ्नन्तु ते सदा। स्नातस्य सार्षपं तैलं स्रुवेणोदुम्बरेण च जुहूयान्मूर्धनि कुशान् सव्येन परिगृह्य च। मितश्च समितश्चैव तथा सालकटङ्कटा कौष्माण्डोराजपुत्रश्च अन्ते स्वाहा समन्वितैः। नामभैर्बलिमन्त्रैश्च नमस्कारसमन्वितैः दद्याच्चतुष्पथेषोऽर्पे कुशानास्तीर्य सर्वशः। कृताकृतां स्तण्डुलांश्च फललोदनमेव च मत्स्यान् पक्वांस्तथैवामान् मांसमेतावदेव तु।
पुष्पं चित्रं सुगन्धं च सुरां च त्रिविधमपि मूलकं पूरिकापोपं तथैवोण्डेरकस्रजम् दूर्वां सर्वप्रपुष्पाणां दत्त्वार्घ्यं पूर्णमण्डलं विनायकस्य जननीम् उपतिष्ठेत्ततोऽम्बिकां रूपं देहि यशो देहि भगं भवति देहि मे पुत्रान् देहि धनं देहि सर्वकामांश्च देहि मे ततः शुक्लाम्बरधरः शुक्लमाल्याणोलेपनः भुजयेत् ब्राह्मणान् दद्यात् वस्त्रयुग्मं गुरोरपि एवं विनायकं पूज्य ग्रहांश्चैव विधानतः कर्मणां फलमाप्नोति श्रियमाप्नोति चोत्तमाम् आदित्यस्य तथा पूजां तिलकं स्वामिनस्तथा महागणपतेश्चैव कुर्वन् सिद्धिम् अवाप्नुयात् श्वेतार्कस्य तु यो मूले महागणपतिकृतः सर्वलक्षणसम्पूर्णः सोऽपि सिद्धकरः स्मृतः सर्वलक्षणसम्पूर्णः सोऽपि सिद्धिकरः स्मृतः संजप्यतेषु चौदेशे विघ्नं नात्र हि देहिनः परमं पूजयेन्नित्यं गन्धमाल्यस्रगादिभिः क्षीणभाग्योऽपि पुरुषः पूजितश्च नरेश्वरः सर्वसिद्धिम् अवाप्नोति जयी भवति सर्वदा सर्वसिद्धिमवाप्नोति जयी भवति सर्वदा इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे गणनाथ शान्तिवर्णनं नाम चतुश्चत्वारिंशदुत्तरशततमोऽध्यायः।